क्षीणो जगे कृणमन्ति विदते कुधीराः यदपूर्वं यशमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन यज्ञस्थायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामयजुगुंखि यस्मिन् प्रतिष्ठिता रत्नाभा विवाराः यस्मिश्चित्तगुं सर्वमूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारतिरस्वानिवयन् मनुष्यान् नीयतेभिः सुभिर्वाजिन इव हृत्प्रतिष्ठन् यदजिरञ्जाविष्टन् तन्मे मनः शिवसङ्कल्पमस्तु।